ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమా ఓం విష్ణుపాదాయ కృష్ణప్రష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మూకం కరోతి వాచాలం పంగుం లంఘయేతి గిరిం యత్కృపతం అహం వందే శ్రీగురుం దినతారణం. పరమానందం మాధవం శ్రీ చైతన్య ఈశ్వరం. హరి ఓం తత్సత్. హరే కృష్ణ. శ్రీ దామోదరష్టకము. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే భ్రజమానం. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే భ్రజమానం. యశోదాభియోలు కాలాబ్ధవమానం పరామృష్టామత్యంతాతో ధృత్యకోప్యా. యశోదాభియోలు కాలాబ్ధవమానం పరామృష్టామత్యంతాతో ధృత్యకోప్యా. रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रम्. रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रम्. मुहुश्वासकं पात्रिरेखाङ्ककण्ठा स्थिताग्रैवं दामोदरं भक्तिबद्धं. मुहुश्वासकं पात्रिरेखाङ्ककण्ठा स्थिताग्रैवं दामोदरं भक्तिबद्धम्. इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमख्यापयन्तम्. इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमख्यापयन्तम्. तदीशितग्नेषु भक्तजितत्वं पुनः प्रेमतस्तं सतावृत्ति वन्दे. तदीशितग्नेषु भक्तजितत्वं पुनः प्रेमतस्तं सतावृत्ति वन्दे. वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणीकं वरेशादभिः. वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणीकं वरेशादभिः. इदं देवपूर्णाद गोपालबालं सता मे मनस्या विरास्तां किमन्यैः. इदं देवपूर्णाद गोपालबालं सदा मे मनस्या विरास्तां किमन्यैः. इदं ते मुकाम्बोजामत्यान्तनीलै ऋतं कुन्तलैः स्निग्धरक्तैश्च गोप्या. इदं ते मुकाम्बोजामत्यान्तनीलै ऋतं कुन्तलैः स्निग्धरक्तैश्च गोप्या. मुहुचुम्बितं बिम्बारक्तादरं मे मनस्या विरसावलं लक्षलाभै. मुहुचुम्बितं बिम्बारक्तादरं मे मनस्या विरसामलं लक्षलाभै.
नमो देवदामोदरानन्द विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् नमो देवदामोदरानन्द विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् कृपा दृष्टिवृष्यादिदीनपदानो गृहानेश मामज्ञं येत्यक्षितृष कृपा दृष्टिवृष्यादिदीनपदानो गृहानेश मामज्ञं येत्यक्षितृष कुबेरात्मजो बद्धमुद्वैव यद्वत् त्वया मोचितो भक्तिभाजो कृतौ च कुबेरात्मजो बद्धमुद्वैव यद्वत् त्वया मोचितो भक्तिभाजो कृतौ च तथा प्रेम भक्तिं स्वकामे प्रयच्छ न मोक्षे ग्रहो मे दामोदरेह तथा प्रेम भक्तिं स्वकामे प्रयच्छ न मोक्षे ग्रहो मे दामोदरेह स्तेस्तु धाम्ने स्फुरदीप्तिधाम्ने त्वदीयोदरायाथा विश्वस्य धाम्ने नमोऽस्तेस्तु धाम्ने स्फुरदीप्तिधाम्ने त्वदीयोदरायाथा विश्वस्य धाम्ने नमो राधिकायै त्वदीयाय प्रियाय नमो नन्तलीलाय देवाय तुभ्यम् नमो राधिकायै त्वदीयाय प्रियायै नमो नन्तलीलाय देवाय तुभ्यम् नमामीश्वरं सच्चिदानन्दरूपम् लसत्कुण्डलं गोकुले ब्राजमानम् नमामीश्वरं सच्चिदानन्दरूपम् लसत्कुण्डलं गोकुले ब्राजमानम् यशोदाभियोलुकलब्धवमानम् परामृष्टमत्यन्ततो धृत्य गोप्या यशोदाभियोलुकलब्धवमानम् परामृष्टमत्यन्ततो धृत्य गोप्या रुदन्तं मोहनेत्रयुग्मं रुजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रम् मोहश्वासकं पत्रिरेकाङ्ककण्ठा रुदन्तं मोहनेत्रयुग्मं रुजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रम् मोहश्वासकं पत्रिरेकाङ्ककण्ठा स्थितग्रैवं दामोदरं भक्तिबद्धं मोहश्वासकं पत्रिरेकाङ्ककण्ठा स्थितग्रैवं दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् तदीशतिज्ञेषु भक्तैर्जितत्वम् पुनः प्रेतत्वं शतावृत्ति वन्दे मोक्षं न मोक्षावधिं वा न चान्यं ऋणेऽहं वरेशादप्रिया वरं देवमोक्षं न मोक्षावधिं वा न चान्यं ऋणेऽहं वरेशादप्रिया इदं देव पुर्नाता गोपालबालं सदा मे मनस्याभिरास्तं किमन्ये इदं देव पुर्नाता गोपालबालम् सदा मे मनस्या विरास्तं किमन्ये ओके मत इदं ते मुकाम्बोजमत्यन्तनीलै कृतं कुन्तलै स्निग्धरक्षैस्य गोप्या इदं ते मुकाम्बोजमत्यन्तनीलै कृतं कुन्तलै स्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्तामलं लक्षलाभै
मुहुश्चुम्बितं बिम्बरक्तादरं मे मनस्याविरास्तामलं लक्षलाभै नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् कृपादृष्टिवृष्ट्यादिदीनं वदानो ग्रहेणे क्षमामजं ये दृश्य कृपादृष्टिवृष्ट्यादिदीनं वदानो ग्रहेणेश मामजं ये दृश्या कुबेरात्मजो बद्धमुत्तेव यद्वात् त्वया मोचितो भक्तिबाजो कृतो च कुबेरात्मजो बद्धमुत्तेव यद्वात् त्वया मोचितो भक्तिबाजो कृतो च तथा प्रेम भक्तिं स्वकाम्ये प्रयच्छ नमोक्षे ग्रहो मेऽस्ति दामोदरेह तथा प्रेम भक्तिं स्वकाम्ये प्रयच्छ नमोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्तेऽस्तु धाम्ने स्फुरतीति धाम्ने त्वदीयोदया धरायाद विश्वास्य धाम्ने नमोस्तेऽस्तु धाम्ने स्फुरति धाम्ने त्वदीयोदरायादस्य धाम्ने नमो राधिकायै दुग्धिप्रियायै नमो नरीलाय नमो नरीलाय देवाय दोभ्यम् नमामीश्वरं सच्चिदानन्दरूपम् नमामीश्वरं सच्चिदानन्दरूपम् लसत्कुण्डलं गोकुले व्रजमानम् नमामीश्वरं सच्चिदानन्दरूपम् लसत्कुण्डलं गोकुले व्रजमानम् यशोदाभियोलुकालाब्धवमानम् यशोदाभियोलुकालाब्धवमानम् परामृष्टमत्यन्तधृत्य गोप्य यशोदाभियोलुकालाब्धवमानम् परामृष्टमत्यन्तधृत्य गोप्या रुदन्तं मुहुर्नेत्रयुक्तं मृजन्तं कराम्बोजयुग्मेन शातङ्कनेत्रम् रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्बोजयुग्मेन शातङ्कनेत्रम् मुहुश्वासकम्बत्रिरेहाङ्गकण्डा स्थितक्रैवं दामोदरं भक्तिभक्तं मुहुश्वासकम्बत्रिरेहाङ्गकण्डा स्थितक्रैवं दामोदरं भक्तिभक्तम् इति दृक्स्वालीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् इति दृक्स्वालीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् तदीयेषितग्नेषु भक्तैर्यतत्वम् पुनः प्रेमतस्तं शतावृत्ति वन्दे तदीयेषितग्नेषु भक्तैर्जितत्वम् पुनः प्रेमतस्तं शतावृत्ति वन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरे सादपीह वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरे सादपीह
इदन्तेव पूर्णाध गोपालबालम् सदा मे मनस्य विरस्थं किमन्यै इदन्तेव पूर्णाध गोपालबालम् सदा मे मनस्य विरस्थं किमन्यै इदन्ते मुखाम्बोजमत्यन्तनीलै ऋतं कुन्तलै स्निग्धरक्तैश्च गोप्या इदन्ते मुखाम्बोजमत्यन्तनीलै ऋतं कुन्तलै स्निग्धरक्तैश्च गोप्या मुहुर्शुम्भितं बिम्बरक्तादरं मे मनस्या विरास्तामलं लक्षलाभै मुहुर्शुम्भितं बिम्बरक्ताधरं मे मनस्या विरास्तामलं लक्षलाभै नमो देवदामोदरनन्त विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् नमो देवदामोदरनन्त विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् कृपादृष्टिवृष्टातिदीनं वदानु गृहाणेश मामज्ञामे दक्षिदृश्या कृपादृष्टिवृष्टातिदीनं वदानु गृहाणेश मामज्ञामे दक्षिदृश्या माताजी अमुदा माताजी पढ़ेंगे कुबेरात्मजौ भक्तमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिवाजौ कृतौ च ततः प्रेम भक्तिं स्वगामे प्रयच्छ न मोक्षे ग्रहो मे स्थितमोदरेक नेक्स्ट पार्वती माताजी पद्मा नमस्तेस्तु दाम्नेस्तु प्रदीप्तिदाम्ने त्वदीये धरायाथ विश्वस्य दाम्ने नमस्तेस्तु दाम्नेस्तु प्रदीप्तिदाम्ने त्वदीयो रदायाथ विश्वस्य दाम्ने नमो राधिकायै त्वदीया प्रियायै नमो नन्तलीलाय देवाय तुभ्यं नमो राधिकायै त्वदीया प्रियायै नमो नन्तलीलाय देवाय तुभ्यं रामेश्वरं सच्चिदानन्दरूपम् लसत्कुण्डलं गोकुले भ्राजमनं यशोदाभियो लोकालाब्धवमानं परामृष्टमत्यन्तातो द्युतगोप्या रुदन्तं मुहुर्नेत्रायुगं युजन्तं कराम्बोजयुग्मेन सतङ्कनेत्रम् मुहुश्वासकं पत्रेरेकाङ्ककण्ठा सीतग्रीवं दामोदरं भक्तिबद्धम् इति दुःस्वलीलाभिरनन्तकुण्डे स्वघोषं निमज्जन्तमख्यापयन्तम् तदीयेषितघ्नेषु भक्तिजितत्वं पुनः प्रेमतस्तं शतावृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं ऋणेऽहं वरेशादपीह इदं तेव पूर्णाद गोपालबालं सदा मे मनस्या विरसं किमन्ये ఇంకో నాలుగు ఇంకొకటి చదవండి చదువునా మాతాజీ इदन्ते मुकाम्बोजमत्यान्तनीलै ऋतं कुन्तलै स्निग्धरक्तैश्च गोप्या इदन्ते मुकाम्बोजमत्यान्तनीलै
ऋतं कुन्तलैः स्निग्धरक्तैः च गोप्या मुहुचुम्बितं बिम्बारक्तादरं मे मनस्याविरास्तामलं लक्षलाभै मुहुचुम्बितं बिम्बारक्तादरं मे मनस्याविरास्तामलं लक्षलाभै नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नम् नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नम् कृपादृष्टिवृष्ट्यादिदीनं बतानो गृहाणेशमग्नमे दक्षिदृश्य कृपादृष्टिवृष्ट्यादिदीनं बतानो गृहाणेशमग्नमे మాతాజీ दक्षिदृश्य ఒక్కసారే చదవండి. మాతాజీ ఒక్కసారే చదవండి. कुबेरात्मजो बद्धमूर्तैव यद्वत् त्वया मोचितो भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकामे प्रयच्छ नमोक्षे ग्रहो मे सीदामोदरेह नमस्ते तु दाम्ने स्फुरादीप्तिदाम्ने तुदीयोदरायाता विश्वास्य दाम्ने नमो राधिकायै तुदीया प्रियायै नमो नन्तलीलाय देवाय तुभ्यं హరే हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण రేఖా మాతాజీ, అముదా మాతాజీ 4 చదవండి మాతాజీ. హరే కృష్ణ. ఫస్ట్ படிக்கட்டு மாதாஜி. ஹரே கிருஷ்ணா. రేఖా మాత పడు స్టార్ట్ పెట్టండి. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే వ్రాజమానం యశోదాభియో లోకలాధవమానం పరామృష్టమత్యంతతో ధృత్య గోప్యా హృదం తం ముహుర్నేత్రం యుగ్మం రుజంతం कराम्भोजयुग्मेन साताङ्कनेत्रम् मुहुश्वासकम्पात्रिरेखाङ्ककण्ठ स्थितग्रैवं दामोदरं भक्तिबद्धम् इति घृत्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तम् आख्यापयन्तम् तदीयेषितजेष्णो भक्तिर्जितत्वं पुनः प्रेमतस्तं सातावृत्ति वन्दे वरं देवं मोक्षं न मोक्षं वादिं वा न चान्यं वृणे अहं वरेशदपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्या विरास्तं किं नयि इदं ते मुखाम्बोजम् अत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धरक्तैश्च गोप्या इदं ते मुखाम्बोजम् अत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धरक्तैश्च गोप्या मुगुश्चुम्बिदं बिम्बरक्तादरं मे मनस्याविरस्तामलं लक्षलाभै मुगुश्चुम्बिदं बिम्बरक्तादरं मे मनस्याविरस्तामलं लक्षलाभै नमो देवदामोदरानन्द विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् नमो देवदामोदरानन्द विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् कृपादृष्टिवृष्ट्यादिदीनवदानो
गृहाणेश मामख्यं एत्यक्षितृष्य कृपा दृष्टिवृष्यादीदीनं वदानु गृहाणेश मामख्यं एत्यक्षितृष्य कुबेरात्मजौ भक्त्यमोत्यैव यत्त्वा त्वयामोऽसिधौ भक्तिभाजौ कृतौ च कुबेरात्मजौ மாதாஜி ஒரு भक्ति வாட்டி படிங்க மாதாஜி, ஒன்ஸ் ஒரு வாட்டி படிங்க. ओके माता कुबेरात्मजौ भक्तमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वगामे प्रयच्छ न मोक्षे ग्रहो मे स्थितामोद रेह नमस्ते सुताम्ने स्फुरतीप्तिताम्ने त्वदीयोदरायाद विश्वस्यताम्ने नमो राधिकायै त्वदीयप्रियायै नमो नन्दलीलाय देवाय तुभ्यम् नमो राधिकायै त्वदीयप्रियायै नमो नन्दलीलाय देवाय तुभ्यम् హరే కృష్ణ. లక్ష్మీబాయి नमामीश्वरं మాతాజీ, సచ్చిదానందరు హరే కృష్ణ లక్ష్మీబాయి మాతాజీ మీరు 4, జయలత మాతాజీ మీరు 4 చదవండి మాతాజీ. ఓకే మాతాజీ. నమామీశ్వరం సచ్చిదానందరూపం లషత్కుండలం గోకులే ప్రాజమానం యశోదాపియోలుపలతవమానం పరామృష్టమద్యంతో దృప్తగోప్యాం ధృతంతం ముహుర్నేత్రయుగ్మం మృజంతం कराम्बोजयुग्मेण सादङ्गनेत्रं मुगुसोऽसगं वर्तिकेङ्गकण्ठा सिदैक्रैव दामोदरं भक्तिपदम् इति कृक्श्रीलाभि आनन्दगुण्टे शोकोशं निमज्जन्तमाख्याभयन्तं तदीयेषु तज्ञेषु भक्तैर्जितत्वं पुनर्प्रेमदस्तं सदा वृत्तिवन्दे वरं देवमोक्षं न मोक्षं वदिं वा न चान्यं वृणीकं वरेशादभिः इदं देवगुणाद गोपालबालं सदा मे मनस्या विरासां किमन्यैः. హరే కృష్ణ. మాతాజీ చదవండి జయలత మాతాజీ. वरं देवमोक्षं नाम इदं ते मुखं भोजमत्यन्तनीलै रक्तं कुन्तलैस्तिग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्तामलं लक्षलाभे नमो देवदामोदर अनन्त विष्णु प्रसीद प्रभो दुःख जलाब्धिमग्नम् कृपा दृष्टिवृष्ट्यातिदिनं बतानु गृहाणेश मामग्नमेध्यक्षिदृश्या कुबेरात्मजो बद्धमुदैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मे स्थिदामोदरेह नमस्ते स्तुदाम्ने स्फुरदीप्तिदाम्ने त्वदीयोदराय धा विश्वस्य दाम्ने नमो राधिकायै त्वदीया प्रियायै नमो नन्तलीलाय देवाय तुभ्यम् नमो राधिकायै त्वदीया प्रियायै नमो నంతలీలాయ దేవాయ తుభ్యం. హరే కృష్ణ. పార్వతీ మాతాజీ మీరు ఇంకొక మాతాజీ బాగా ప్రాక్టీస్ వాళ్ళు రండి మాతాజీ. పార్వతీ మాతాజీ మీరు 4, ఇంకెవరు మాతాజీ ఒకరు చదివేయండి, కంప్లీట్ చేస్తాం. నేను చదువునా? కంప్లీట్ సచ్చిదానందరూపం లసత్కుండలం గోకులే బ్రాజమానం యశోదాభియోలుకలబ్ధావమానం పరామృష్టమత్యంతతో దృత్య గోప్యా
रुदन्तं मुहुर्नेत्रयुग्मं रुजन्तं कराम्बोजयुग्मेन साकङ्करीत्रम् मुहुश्वासकं पत्रिरेखाङ्ककण्ठ स्थिताग्रैवं दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभियानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् तदीयेषिताज्ञेषु भक्तैर्चितत्वम् पुनः प्रेमतस्तं शतवृत्ति वन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं मृणेऽहं वरे साधिपीह इदं ते वपुर्नाथ गोपालबालं सदा मे मनस्या विरास्तां मन्ये। इदं माताजी काम्बोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धारक्तैश्च गोप्या मुहुचुम्बितं बिम्बारक्तधरं मे मनस्या विरास्तम् अलं लक्षलाभैः नमो देव दामोदर विष्णो प्रसीद प्रभो दुःखज्वालाभिमग्नम् कृपा दृष्टिवृष्ट्याति दीनं पतानो गृहाणि क्षमामज्ञ मेदशि दृश्यम् कुबेरात्मजौ भद्रभूतैव यद्वत् त्वया मोचितौ भक्तिबाजौ कृतौ च तथा प्रेम भक्तिं स्वकामे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते सुदाम्ने स्फुरदीप्तिदाम्ने त्वदीयोदरायाता विश्वस्य दाम्ने नमो राधिकायै त्वदीयप्रियायै नमो अनन्तलीलाया देवाय तुभ्यम् हरे कृष्ण మాతాజీ వచ్చలా మాతాజీ మీరు 4 చదవండి. ఇంకా ఎవరు చదువుతారు మాతాజీ? ఇంకొక 4 నేను చదవనా మాతాజీ? చదవండి. రజనీ మాతాజీ చదవండి. రజనీ మాతాజీ. హరే కృష్ణ. నమామీశ్వరం సచ్చిదానందరూపం రసత్కుండలం గోకులే వ్రాజమనం యశోదాభియోలుకాలాప్తవమానం పరామృష్టమత్యంతతో ధృత్య గోప్యా रुदन्तं मुहुर्नेत्रयुगं रुजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रं मुहुःश्वसकाम्पत्रिरेकाङ्ककण्ठा स्थितैग्रेवं दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् तदीयेषितज्ञेषु भक्तेर्च्युतत्वं पुनः प्रेमतस्तं शतावृत्ति वन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं मृणेऽहं वरेशादपीह इदं ते वपुर्नाद गोपालबालं सदा मे मनस्या विरस्तां किमन्तै इदं ते मुकाम्बोजमत्यन्तनीलैः ऋतं कुन्तलैः स्निग्धरक्तैः च गोप्या मुहुश्चुम्बितं बिम्बरक्तादरं मे मनस्या विरास्तामलं लक्षलाभैः नमो देव दामोदरानन्त विष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नम् कृपा दृष्टिवृष्ट्यातिदिनं बतानु गृहाणे क्षमामज्ञामे दृश्यदृश्या कुबेरात्मजौ बद्धमुर्वै यद्वत् त्वया मोचितौ भक्तिभजौ कृतौ च तथा प्रेम भक्तिं स्वकामे प्रयच्छ न मोक्षग्रहो मेऽस्ति दामोदरेह नमस्तेस्तु दाम्नेस्तु रब्दीप्तिदाम्ने
त्वदीयोदरायात विश्वासदाम्ने नमो राधिकायै त्वदीया प्रियायै नमो नन्तलीलाय देवाय तुभ्यं नमो राधिकायै त्वदीया విజయమాతాజీ प्रियायै नमो नन्तलीलाय देवाय तुभ्यं హరే కృష్ణ. విజయమాతాజీ నమామి స్టార్ట్ చేయండి. విజయమాతాజీ. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే వ్రాజమానం యశోదాభియోలోకలాప్తవమానం పరామృష్టమత్యంతతో దృచ్య గోప్యా రుదంతం ముహుర్నేతయుగ్మం మృజంతం కరం భోజయుగ్మేన సతంకనేత్రం ముహుం శ్వాసకంపత్రిరేఖాఖండ స్నితగ్రైవ దామోదర భక్తిబద్ధం ఇతి దృక్స్వలీలాభ